ओम भगवते श्रीरामचंद्राय नमः। ओम श्री गुरुभ्यो नमः। अथ बालकांडम् अष्टमः सर्गः। तस्य चैवं प्रभावस्य धर्मज्ञस्य महात्मनः सुतार्थं तप्यमानस्य नासीद्वंशकरः सुतः चिन्तयानस्य तस्यैवं बुद्धिरासीन्महात्मनः सुतार्थं वाजिमेधेन किमर्थं न यजाम्यहम् स निश्चितां मतिं कृत्वा यष्टव्यमिति बुद्धिमान् मन्त्रिभिः सह धर्मात्मा सर्वैरपि कृतात्मभिः ततो ब्रवीन्महातेजाः सुमन्त्रं मन्त्रिसत्तमो शीघ्रमानय मे सर्वान् गुरूंस्तान् सपुरोहितान् ततः सुमन्त्रस्त्वरितं गत्वा त्वरितविक्रमः समानयत् सतान् सर्वान् समस्तान् वेदपारगान् सुयज्ञं वामदेवं च जाबालिमतकाश्यपं पुरोहितं वसिष्ठं च ये चाप्यन्ये द्विजोत्तमाः तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा इदं धर्मार्थसहितं श्लक्षणं वचनमब्रवीत् मम लालप्यमानस्य सुतार्थं नास्ति वै सुखं तदर्थं हयमेधेन यक्ष्यामीति मतिर्मम तदहं यष्टुमिच्छामि शास्त्रदृष्टेन कर्मणा कथं प्राप्स्याम्यहं कामं बुद्धिरत्र विचिन्त्यताम् ततः साध्विति तद्वाक्यं ब्राह्मणाः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखेरितम् ऊचुश्च परमप्रीताः सर्वे दशरथं वचः सम्भाराः सम्प्रियन्तान्ते तुरगश्च विमुच्यतां सरयवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयतां सर्वथा प्राप्स्यसे पुत्रानभिप्रेयतांश्च पार्थिव यस्य ते धार्मिकी बुद्धिः इयं पुत्रार्थमागता ततस्तुष्टो भवद्राजा श्रुत्वैतद्विजभाषितम् अमात्या नब्रवीद्राजा हर्षव्याकुललोचनः सम्भाराः सम्प्रियन्तां मे गुरूणां वचनादिह समर्थाधिष्ठितश्चाश्वः सोपाध्यायो विमुच्यतां सरयवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयतां शान्तयश्चापि वर्धन्तां यथा कल्पं यथा विधि शक्यः प्राप्तुमयं यज्ञः सर्वेणापि महीक्षिता नापराधो भवेत् कष्टो यद्यस्मिन् क्रतुसत्तमे छिद्रं हि मृगयन्ते स्म विद्वांसो ब्रह्मराक्षसाः विधिहीनस्य यज्ञस्य सद्यः कर्ता विनश्यति तद्यथा विधिपूर्वं मे कर्तुरेष समाप्यते तथा विधानं क्रियतां समर्थाः साधनेष्विति तथेति चाब्रुवन् सर्वे मन्त्रिणः प्रतिपूजिताः पार्थिवेन्द्रस्य तद्वाक्यं यथा पूर्वं निशम्यते तथा द्विजास्ते धर्मज्ञा वर्धयन्तो नृपोत्तमम् अनुज्ञातास्ततः सर्वे पुनर्जग्मुर्यथा गतं विसर्जयित्वा तान् विप्रान् सचिवानिदमब्रवीत् ऋत्विग्भिरुपसन्दिष्टो यथावत् क्रतुराप्यताम् इत्युक्त्वा नृपशार्दूलः सचिवान् समुपस्थितान् विसर्जयित्वा स्वं वेश्म प्रविवेश महामतिः ततः स गत्वा ताः पत्नीर्नरेन्द्रो हृदयङ्गमाः उवाच दीक्षां विशत यक्ष्येऽहं सुतकारणात् तत् तासां तेनातिकान्तेन वचनेन सुवर्चसां मुखपद्मान्यशोभन्त पद्मानीव हिमात्यये इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डेष्टमः सर्गः। भगवते श्रीरामचन्द्रार्पणमस्तु।